इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका ऋचा झा। आदौ मुख्यवार्ताः। विदेशमन्त्री डॉक्टर एस जयशंकरः प्रोदीरितवान् यत् स्वकीय राष्ट्रिय सम्प्रभुतां यथावदेव स्थापयितुं फिलीपीन्स् देशस्य प्रयासानां भारतं समर्थनं विदधाति। श्रीलङ्कायाः राष्ट्रपतिः रानिल विक्रमसिंघे भारतस्योपलब्धिं प्रशंसितवान्। उक्तवान् च यत् भारतेन आंकिकीय सार्वजनिक आधारभूत संरचना क्षेत्रे कृतानां कार्याणां प्रतिकृतिः श्रीलङ्कायाः हिताय वर्तते। भारत राष्ट्रीय समितेः नेत्री के कविता दिल्युत्पाद शुल्क नीति प्रवञ्चना सम्बद्धे धनशोधन प्रकरणे अप्रैल मासस्य 9 दिनाङ्कं यावत् न्यायिक निगडने भविष्यति। जम्मू कश्मीर राज्ये वार्षिकीय अमरनाथ यात्रार्थं सर्वसज्जता समारब्धा। अपि च टेनिस् इति प्रतिस्पर्धायां भारतास्ट्रेलियाई देशयोः युगलं रोहन बोपन्ना मैथ्यू एबडेनश्च मियामी मास्टर्स ATP 1000 प्रतिस्पर्धायाः पुरुषयुगलस्य प्रागुपान्त्यचक्रे समाविष्टवन्तौ। अथ वार्ताः विस्तरेण। विदेशमन्त्री डॉक्टर एस जयशंकरः प्रोदीरितवान् यत् स्वकीय राष्ट्रिय सम्प्रभुतां यथावदेव स्थापयितुं फिलीपीन्स् देशस्य प्रयासानां भारतं समर्थनं विदधाति। मनीला नगरे अद्य फिलीपीन्स् देशस्य विदेशमन्त्रिणा एनरिक मेनालो इत्यनेन सह वार्ताहरान् सम्बोधयन् डॉक्टर जयशंकरः सूचितवान् यत् प्रत्येकं देशस्य समीपे तस्य राष्ट्रिय सम्प्रभुतां तदवदेव स्थापयितुम् अपि च क्रियान्वयनस्य अधिकारो वर्तते। ध्यातव्यं वर्तते यत् विदेशमन्त्रिणः वक्तव्यमिदं दक्षिणीय चीन सागरे चीनदेशेन सह फिलीपीन्स् इत्येतस्य सागरीय विवादस्य अनन्तरं प्रकाशे आगतम्। डॉक्टर जयशंकरः सबलं प्रत्यपादयत् यत् भारतम् आसियान देशानां केन्द्रीकरणं समन्वयनम् ऐक्यभावश्च इत्येतेषां समर्थको वर्तते। विदेशमन्त्री अग्रे उक्तवान् यत् भारतं नियमाधारित शासनस्य कठोरानुपालनात् अस्मिन् क्षेत्रस्य सुदृढप्रगतौ समृद्धौ च विश्वासं वर्तते। एतस्मिन् प्रकरणे सागरीय संविधानस्य अन्तर्गतं मान्यता प्राप्तस्य सागरीय विधीनां सम्बन्धे संयुक्तराष्ट्रस्य 1990 तमस्य UMCLOS इत्येतस्य घोषणायाः विशेषमहत्त्वं विद्यते। सम्पूर्णतया सह अस्य नियमस्य पालनं भवेत्। श्रीलङ्कायाः राष्ट्रपतिः रानिल विक्रमसिंघे उक्तवान् यत् भारतम् आगामिषु वर्षेषु विकासकेन्द्रं भविष्यति। भारतेन आंकिकीय सार्वजनिकाधारभूत संरक्षणा क्षेत्रे कृतानां कार्याणां प्रतिकृतिः अथ तस्य सफलतायां विश्वासः श्रीलङ्कायाः हिताय वर्तते। एतद्वक्तव्यम् असौ अद्य कोलंबो नगरे भारतीयोच्चायोगद्वारा आयोजिते आंकिकीय सार्वजनिकाधारभूत संरचनाधारिते सम्मेलने प्रदत्तवान्। श्री विक्रमसिंघे उक्तवान् यत् विगते वर्षे स्वीय भारत यात्रावधौ असौ प्रधानमन्त्रिणा नरेन्द्र मोदिना सह श्रीलङ्कायाः सम्भाव्यानेषु अवसरेषु च चर्चां कृतवान् तथा आंकिकीय सार्वजनिक आधारभूत क्षेत्रस्य तत्त्वानि आनयनस्य निर्णयं कृतवान्। भारत राष्ट्रीय समितेः नेत्री के कविता दिल्युत्पाद शुल्क नीति प्रवञ्चना सम्बद्धे धनशोधन प्रकरणे अप्रैल मासस्य 9 दिनाङ्कं यावत् न्यायिक निगडने भविष्यति। अद्य प्रवर्तननिदेशालयस्य अभिरक्षणावधि समाप्त्यनन्तर सा दिल्ल्याः न्यायालयस्य सम्मुखे उपस्थिता जाता। प्रवर्तननिदेशालयेन कवितां 15 दिवसानां कृते न्यायिकनिगडने प्रेषणस्य निर्णयानन्तरं राउज़ एवेन्यू न्यायालयस्य विशिष्ट न्यायाधीशः कावेरी बावेजा आदेशं पारितवती। प्रवर्तननिदेशालयेन तर्कः प्रदत्तः यत् उत्पाद शुल्क नीति प्रकरणे कवितायाः भूमिकायाः परीक्षणम् अधुनापि प्रचलति।
संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। जम्मू कश्मीर राज्ये वार्षिकीय अमरनाथ यात्रार्थं सर्वसज्जता समारब्धा, यतोहि जम्मू संभागस्य 10 जनपदेषु स्वास्थ्य प्रमाणपत्राणां व्यवस्था क्रियते, येन हि तीर्थयात्रिभ्यः निर्दिष्टतिथेः स्वीय यात्रायाः प्रारम्भणाय अनुमतिं मेलितुं शक्यते। सम्पूर्णक्षेत्रस्य स्वास्थ्य केन्द्रेभ्यः 12,100 चिकित्सकेभ्यः अनिवार्य स्वास्थ्य प्रमाणपत्र प्रदानस्य कार्यं समर्पितमस्ति, यत् आभासीय यात्रिपञ्जीकरणाय आवश्यकं विद्यते। अवधेयं वर्तते यत् श्री अमरनाथ श्राइन बोर्ड इत्यनेन यात्रा प्रारम्भस्य तिथिः जून मासस्य 29 दिनाङ्कः प्रख्यापिता। यात्रिपञ्जीकरणस्य स्पष्टतिथिः अग्रिमेषु दिनेषु कारयिष्यते। पीपल्स डेमोक्रेटिक अलायंस इत्यस्य प्रत्याशी डॉक्टर चुम्बेन मरी नागालैंडस्य एकमात्र लोकसभासनाय स्वीय नामाङ्कनं कृतवान्। पीपल्स डेमोक्रेटिक अलायंस इत्येतदन्तर्गतं नेशनलिस्ट डेमोक्रेटिक प्रोग्रेसिव पार्टी, भारतीय जनता पार्टी, नेशनलिस्ट कांग्रेस पार्टी, जनता दल, RPI अठावले, LJP रामविलास, नेशनल पीपल्स पार्टी, नागा पीपल्स पार्टी, इंडिपेंडेंट पार्टी इत्येतानि दलानि सम्मिलितानि सन्ति। भारतीय राष्ट्रिय कांग्रेस दलस्य प्रत्याशी S सुपोंग मेरेन जमीरः अपि स्वीय नामाङ्कनं कृतवान्। नागालैंडे आगामी लोकसभा निर्वाचनाय अधुना यावत् आहत्य 3 प्रत्याशिनः स्वीय नामाङ्कनं कृतवन्तः। प्रथमचरणीय निर्वाचनाय नामाङ्कन प्रक्रिया श्वः समाप्तो भविष्यति। असम राज्ये भारतीय जनता पार्टी इति दलस्य वरिष्ठ नेता केन्द्रीय मन्त्री च सर्वानन्दः सोनोवालः अद्य डिब्रूगढ़ क्षेत्रात् स्वीय नामाङ्कनपत्रं प्रपूरितवान्। नामाङ्कन प्रपूरणावधौ ADA दलस्य अनेके वरिष्ठ नेतारः तेन सह आसन्। लखीमपुरस्य सांसदः प्रधान बरुआ इत्येषः अपि अस्मात् क्षेत्रात् पुनर्निर्वाचनाय स्वकीय नामाङ्कनपत्रं पूरितवान्। अत्रावधौ असम राज्यस्य मुख्यमन्त्री हिमन्त बिस्वा शर्मा इत्येषः तेन सार्धम् उपस्थितः आसीत्। कांग्रेस सांसदः पूर्व मुख्यमन्त्री तरुण गोगोई इत्यस्य सुपुत्रः गौरव गोगोई अद्य जोरहाट लोकसभा क्षेत्रात् स्वीय नामाङ्कनं पूरितवान्। मद्यनीति प्रकरणे दिल्ल्याः मुख्यमन्त्रिणः अरविन्द केजरीवालस्य निगडानन्तरं तस्य त्यागपत्रस्य अभ्यर्थनाम् आलक्ष्य भाजपादलेन अद्य राष्ट्रियराजधान्यां प्रदर्शनं कृतम्। भाजपादलस्य कार्यकर्तृभिः ITO इत्येतस्मात् स्थलात् दिल्ली सचिवालयं यावत् पदयात्रा कृता। एतन्मध्ये आम आदमी पार्टी इति दलस्य कार्यकर्तृभिः अपि दिल्ल्यां केजरीवालस्य निगडनम् आलक्ष्य विरोधप्रदर्शनं कृतम्। भारतर्तु विज्ञान विभागेन उक्तं यत् अद्य अरुणाचलप्रदेशासम मेघालयेषु अतिवृष्ट्याः सम्भावना वर्तते। सूच्यते यत् नागालैंड, मणिपुर, मिजोरम, त्रिपुरा, सिक्किम, उपहिमालय, पश्चिम बंगाल, गांगीय पश्चिम बंगालेषु अद्य सामान्य वृष्टिः भविष्यति। एशिया प्रशांत आर्थिक सहयोग जलवायु केन्द्रस्य पूर्वानुमानानुसारी जुलाई मासतः सितंबर मासं यावत् यदा प्रावृट्कालः स्वीयोच्चस्तरे भविष्यति तदा भारते सामान्यतः अतिवृष्टिः सम्भाव्यते। जलवायु केन्द्रेण भारताय प्रावृट्कालस्य अस्य वर्षस्य प्रथमः पूर्वानुमानः प्रख्यापितः। एतस्मिन् पूर्वानुमाने अप्रैल मासतः जून मासपर्यन्तम् अथ च जुलाई मासतः सितंबर मासं यावत् सामकलनद्वयं पृथगेव प्रख्यापितः। टेनिस् इति प्रतिस्पर्धायां भारतास्ट्रेलियाई देशयोः युगलं रोहन बोपन्ना मैथ्यू एबडेनश्च मियामी मास्टर्स ATP 1000 प्रतिस्पर्धायाः पुरुषयुगलस्य प्रागुपान्त्यचक्रे समाविष्टवन्तौ इति वार्ताः।